गणपते गणेश त्वां त्वां गणेशो गणपते गणपते गणेश त्वां गणपत इति गणपते गणेश त्वां त्वां गणेशो गणेश त्वामाहुराहुस्त्वां गणेशो गणेश त्वामाहुः त्वामाहुराहुस्त्वां त्वामाहुर्विप्रातमं विप्रातममाहुस्त्वां त्वामाहुर्विप्रातमम् आहुर्विप्रातमं विप्रातममाहुराहुर्विप्रातमं कवीनां कवीनां विप्रातममाहुराहुर्विप्रातमं कवीनां विप्रातमं कवीनां कवीनां विप्रातमं विप्रातमं कवीनां विप्रातममिति विप्रातमं कवीनामिति कवीनां नरते नरते त्वत्त्वधृते नरते त्वदे ऋते त्वत्त्वधृतरते त्वत्क्रियते क्रियते त्वधृतरते त्वत्क्रियते त्वत्क्रियते क्रियते त्वत्त्वत्क्रियते किं किं क्रियते त्वत्त्वत्क्रियते किं क्रियते किं किं क्रियते क्रियते किञ्चन चन किं क्रियते क्रियते किञ्चन किंचन चन किं किंचनार आरे चन किं किंचनारे चनार आरे चन चनारे महां महामारे चन चनारे महां आरे महां महामार आरे महामर्कमर्कं महामार आरे महामर्कं महामर्कमर्कं महां महामर्कं माघवन् मघवन् नर्कं महां महामर्कं माघवन् अर्कं माघवन् मघवन् नर्कमर्कं माघवन् चित्रं चित्रमाघवन् नर्कमर्कं माघवन् चित्रं मघवन् चित्रं चित्रं माघवन् मघवन् चित्रमर्चार्च चित्रं माघवन् मघवन् चित्रमर्चा मघवन् विदे मघवन् चित्रमर्चार्च चित्रं चित्रमर्चा अर्चेत्यर्च ब्रह्माणस्पते त्वमस्य गन्धासूक्तस्य बोधितनादिञ्च चिन्वा विश्वं तद्भद्रं यदवं देवा बृहत्वा देव विदधेः